జరుగుతున్నంతసేపు ఒకరితో ఒకరు మాట్లాడుకోకుండా అర్చకులు చేసేటువంటి విధి విధానాలను చూస్తూ స్వామివారి అమ్మవారి యొక్క కృపకు పాత్రులు కండి. మేము సంకల్పం చెప్తాము. సంకల్పం చెప్పినప్పుడు మీరు కూడా మనస్సులోనే సంకల్పించుకుంటూ మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామాలు కూడా మనస్సులోనే స్మరించుకుంటూ అమ్మవారిని ప్రార్థించండి. శుక్లాంబరధరం విష్ణుం జజవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యశ్వద్వరదవక్తాక్షపారిసజ్జాపరిష్ఠితం విఘ్నం నిఘ్నం జదదం విశ్వక్షేణం సమాక్షయే. గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణ విజయ ప్రాప్తే శ్వేతవరహాః కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమ వర్షే భర్తఖండే మేరోః అశ్విన్న వర్తమానే. విశ్వావసో నామ సంవత్సరే ఉత్తరాయణే శిశిర ఋతు ఫాల్గుణమాసే శుక్లపక్షే ఏకాదశ్యాయాం వాసరః వాసరస్తు భృగువాసరస్తాయాం ఆరుద్రా నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం మశ్యాం శుభదితో శ్రీ భగవదాజ్ఞాయ భగవత్కైంకర్య రూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీపద్మావతి దివ్య శ్రీచరణారవిందయోః రాజరాజ్ ధర్మార్థకామమోక్షచతుర్విలబలపురుషార్థసిద్ధ్యర్థం ఇష్టకామ్యార్థసిద్ధ్యర్థం మనోవాంఛతాబలపున్నబలసిద్ధ్యర్థం రాజద్వారీ సర్వకార్యానుకూలసిద్ధ్యర్థం శ్రీపద్మావతీ పరిపూర్ణకటాక్షసిద్ధ్యర్థం శ్రీపద్మావతీ దివ్య శ్రీచరణారవిందయోః ప్రాతకాల కళ్యాణోత్సవాంగా ఆచార్యముఖేన కారయిష్యే ఇతి సంకల్ప్య మంత్రమూర్తి పాహి అలమేల్ మంగ మహోదరి దేవి అలమేల్ మంగ. ఓం శ్రీ పద్మావతి దేవిயை நமக. விந்தைகள் புரியும் திருமகளே வீரலக்ஷ்மியே, வித்தைகள் தரும் திருமகளே வித்யாலக்ஷ்மியே, சத்திய ஞானம் அருளுபவளே ஞானலக்ஷ்மியே, பரம கிருபாகரியான காருண்ய லக்ஷ்மியே, வேங்குழல் இசையில் எழுபவளே நாதலக்ஷ்மியே, இயலாய் இசையாய் ஆனவளே கீதாலக்ஷ்மியே, திருவாலின் திருமார்பில் திகழ்பவளே ஸ்ரீ மகாலட்சுமியே, என் உள்ளமதில் குடியேற வருவாய் பத்மலக்ஷ்மியே என்று இந்த பத்மாவதி தாயாரை வெள்ளிக்கிழமை தன்னில் செழிக்க வந்த அந்த செந்திருவை போற்றுவோம். பக்தர்களே, அந்த ஸ்ரீ மகாலட்சுமியின் சொரூபமே நமது ஸ்ரீ பத்மாவதி தாயார். அந்த தாயாருக்கு உகந்த வெள்ளிக்கிழமை நன்னாளில் இப்போது தாயாருக்கு அவளது மணாளரான சீனிவாச பெருமானோடு நடைபெறும் நித்திய கல்யாண வைபவம் இது. பக்தர்களே, இதை தரிசித்து திவ்ய தம்பதிகளின் திருவருளை பெறுவதற்கு பக்தர்கள் அனைவரையும் வரவேற்பது திருமதி TK லக்ஷ்மி கிருஷ்ண சுவாமி. இப்போது பாஞ்சராத்திர ஆகமப்படி கலச பூஜை, விஸ்வக்சேனரின் ஆராதனம், புண்ணியாக வாச்சன கைங்கரியம் இவை அனைத்தும் ஒன்றன் பின் ஒன்றாக நடைபெற உள்ளது.
பத்மப்பிரியே பத்மினி பத்மஹஸ்தே பத்மாலயே பத்மதலாயதாக்ஷி. இந்த ஸ்லோக வரிகளின் பொருளை பார்ப்போமானால், தாயாருக்கு அனைத்து புஷ்பங்களிலும் தாமரை புஷ்பன் மீதுதான் பிரியம் அதிகமாம். ஆகவேதான் அவள் பத்மப்பிரியே. அடுத்து பத்மினி. பத்மினி என்றால் தாமரை கொடி. மகாலட்சுமி தாமரை கொடி போல எம்பெருமானை தழுவிக் கொண்டிருக்கிறாளாம். பெண்களில் உத்தமமான லட்சணம் உடையவர்களை பத்மினி ஜாதி என்பார்கள். அதாவது தாமரை புஷ்பம் போன்ற சுகுமாரி. தாயாரின் திருக்கரத்தில் தாமரை புஷ்பம் இருப்பதால் அவள் பத்மஹஸ்தே. அவள் நித்தியவாசம் செய்யும் இடங்கள் நிறைய இருந்தாலும் தாமரை மலரில் அமர்ந்திருப்பது அனைவருக்கும் தெரிந்த விஷயம்தானே. ஆகவேதான் அவள் பத்மாலயே. அவளுடைய திருவிழிகளோ விரிந்த தாமரை. ஆகவே அவள் பத்மதலாயதாக்ஷி. அவளுடைய திருவுருவமும் தாமரை, அவளுடைய திருமுகமும் தாமரை. ஆகவே அவள் பத்மமுகி. பக்தர்களே, தாமரை புஷ்பத்தை மாலையாக அணிந்திருப்பவரால் பத்ம மாலாதரா தேவி. ஆக மொத்தத்தில் தாயாரிடம் மாறாத பிரியம் வைத்திருக்கும் அந்த பத்மநாபனின் இதயத்தில் குடியிருப்பதால் பத்மநாப பிரியே. ஆக மொத்தத்தில் இந்த பத்மப்பிரியலான ஸ்ரீ மகாலட்சுமியை இப்போது நாம் இருகரம் கூப்பி சேவித்து அவளுடைய திவ்ய அருளை இப்போது நாம் பெறலாம். இதோ இப்போது நடந்து கொண்டிருப்பது கலச பூஜையும் அதைத் தொடர்ந்தாற்போல் புண்ணியாவாச்சன கைங்கரியமும். ஒவ்வொரு வெள்ளிக்கிழமையும் எம்பெரும் தாயாருக்கு நடைபெறுவது தோற்றோற்சவம். எப்போதும் நாம் பார்த்திருக்கலாம். SVBC பக்தி சேனல் வழியாக பகல் 3 மணிக்கு இந்த திருமஞ்சன சேவையை நாம் தரிசிக்க முடியும். ஸ்ரீ பத்மாவதி தாயாருக்கு அதாவது கோவிலிலிருந்து 100 அடி தூரத்தில் ஒரு தோட்டம். இதை தோழப்ப கார்டன், அதாவது தோழப்ப பூங்கா என்பார்கள். வெள்ளிக்கிழமை தோட்டம் என்று கூட அழைப்பதுண்டு. அதனுடைய மையத்தில் 16 தூண்களோடு ஒரு வசந்த மண்டபம். ஒவ்வொரு வெள்ளிக்கிழமையும் தாயாருக்கு அங்குதான் திருமஞ்சனம் நடைபெறும். பக்தர்களே, அந்த தாயாரை அந்த ஸ்தபன திருமஞ்சனத்தின் போது எத்தனையோ பக்தர்கள் வந்து தரிசிக்கிறார்கள். தாயாரை பற்றி இன்னொரு சுவாரஸ்யமான விஷயம் கூட உள்ளது. முன்காலத்தில் நெசவாளர்களில் 2 பிரிவுகள் இருந்தார்களாம். பத்மசாலி, பட்டுசாலி. இவர்கள் ஒன்றாக இருந்தால் கூட அவர்களுக்குள் சில வேறுபாடுகளும் உண்டு. 16ஆம் நூற்றாண்டில் இவர்கள் இருவருக்கும் ஒரு பெரிய விவாதம் வந்ததாம். அது என்னவெனில், அலர்மேல் மங்கை தாயார் தங்கள் வகுப்பினை சேர்ந்தவள் என்கிற ஒரு சண்டை. ஆகவே இவர்கள் தாளப்பாக்க சின்ன திருமணாச்சாரியிடம் போய் வேண்டிக் கொண்டார்களாம் தங்களுக்கு இதற்கு எப்படியாவது ஒரு மத்தியஸ்தம் செய்யும்படி. அவரோ இருவருக்கும் சொல்ல முடியாமல் தாயாரை வேண்ட, தாயார் அசரசியாக தான் பத்மசாலி வகுப்பை சேர்ந்தவள் என்று அருளினாளாம். ஆகவேதான் தாயாரின் உற்சவத்தில் அவர்கள் அனுப்பும் முதல் மரியாதையை நான் ஏற்பேன் என்றும் தீர்ப்பு சொன்னாளாம். பக்தர்களே, இந்த தீர்ப்பு செப்பு தகடில் எழுதப்பட்டு இன்றும் கூட கோவிலில் உள்ளது. तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्तु नीति सहमा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये
दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। बसवः वै इडा स्वयम् एति दत्ते एकामम् एव आत्मना पशूनाम् एति दत्ते एनाहि अन्यः कामम् पशूनाम् प्रयच्छतीति प्रायच्छति वाचः पतये त्वा आहुतं प्रेति अश्नामि इति आह वाचम् एव तत् भागधेयेनेति भागाधेयेन प्रीणाति सदसः पतये त्वा आहुतं प्रेति अश्नामि इति आह स्वगाकृत्या इति स्वगाकृत्यै चतुरवत्तमिति चतुः अवत्तं भवति हविः वै चतुरवत्तमिति चतुः अवत्तं पशवः चतुरवत्तमिति चतुः अवत्तं यत् होता प्राश्नीयादिति प्राश्नीयात् होता आर्तिम् एति ऋच्छेत् यत् अग्नौ जुहुयात् रुद्राय पशून् अपीति दध्यात् अपशुः यजमानः स्यात् वाचः पतये त्वा हुतं प्रेति अश्नामि इति आह परोक्षमिति परः अक्षम् एव एनत् जुहोति सदसः पतये त्वा हुतं प्रेति अश्नामि इति आह स्वगाकृत्या इति स्वगाकृत्यै प्रेति अश्नन्ति तीर्थे एव प्रेति अश्नन्ति दक्षिणां ददाति तीर्थे एव दक्षिणां ददाति वीति वै एतत् यज्ञम् छिन्दन्ति यत् मध्यतः प्राश्न्यन्तीति प्राश्न्यन्ति अद्भिरित्यतभिः मार्जयन्ते आपः वै सर्वाः देवताः देवताभिः एव यज्ञम् समिति तन्वन्ति देवाः वै यज्ञात् रुद्रम् अन्तः आयन् सः यज्ञम् अविध्यत् तं देवाः अभिसमिति अगच्छन्त कल्पता नः इदम् इति ते अब्रुवन् स्विष्टमिति सु इष्टं वै नः इदं भविष्यति यत् इमं राधयिष्यामः इति तत् स्विष्टकृत इति स्विष्टाकृतः स्विष्टकृत्वमिति स्विष्टकृते त्वं तस्य आविद्धमित्याविद्धं निरिति अकृन्तन् यवेन सम्मितमिति सम्मितं तस्मात् यवमात्रमिति यवमात्रम् अवेति ध्येत् यत् ज्यायः अवद्येदित्यवद्येत् रोपयेत् तत् यज्ञस्य यत् उपेति च स्तृणीयात् अभीति च धारयेत् उभयतः सग्विश्वायीत्युभयतः सग्विश्वायी कुर्यात् अवदायेत्यवादाय अभीति घारयति द्विः समिति पद्यते द्विपादिति द्विपात् यजमानः प्रतिष्ठित्य इति प्रतिष्ठित्यै यत् तिरश्चीनम् अतिहरेदित्यतिहरेत् अनभिविद्धमित्यनभिविद्धं यज्ञस्य अभीति विध्येत् अग्रेण परीति हरति तीर्थेन एव परीति हरति तत् पूष्णे परीति अहरन् तत् पूषा प्राश्येति प्राश्य दतः अरुणत् तस्मात् पूषा प्रपिष्टभाग इति प्रपिष्टभागः अदन्तकः हि तं देवाः अब्रुवन् वीति वै अयम् आर्धि अप्राशित्रिय इत्यप्राशित्रियः वै अयम् अभूत् इति तत् बृहस्पतये परीति अहरन् सः अबिभेत् बृहस्पतिः इत्थं द्वावास्यः आर्तिम् एति अरिष्यति इति सः एतं मन्त्रम् अपश्यत् सूर्यस्य त्वा चक्षुषा प्रतीति पश्यामि इति अब्रवीत् न हि सूर्यस्य चक्षुः किं च न हिनस्ति सः अबिभेत् प्रतिगृह्णन्तमिति प्रतिगृह्णन्तं मा आहिगंसिष्यति इति देवस्य त्वा सवितुः प्रसव इति प्रसवे अश्विनोः बाहुभ्यामिति बाहुभ्यां पूष्णः हस्ताभ्यां प्रतीति गृह्णामि इति अब्रवीत् सवितृप्रसूत इति सवितृप्रसूतः एव एनत् ब्रह्मणा देवताभिः प्रतीति अगृह्णात् सः अबिभेत् प्राश्न्यन्तमिति प्राश्न्यन्तं मा आहिगंसिष्यति हिगंसिष्यसि इति मा आहिगंसिष्यति इति अग्नेः त्वा आस्येन प्रेति अश्नामि इति अब्रवीत् न हि अग्नेः
आस्यं किं च नाहि नस्ति सः अबिभेत् प्राशितमिति प्राशितं आहिगं शिष्यसि इति ब्राह्मणस्य उदरेण इति अब्रवीत् न हि ब्राह्मणस्य उदरं किं च नाहि नस्ति बृहस्पतेः ब्रह्मणा इति सः हि ब्रह्मिष्ठः अपेति वै एतस्मात् प्राणा इति प्राणाः क्रामन्ति यः प्राशित्रमिति प्राशित्रम् प्राश्न्यातीति प्राश्न्याति अद्भिरित्यतभिः मार्जयित्वा प्राणानिति प्राणान् समिति वृषते अमृतं वै प्राणा इति प्राणाः अमृतम् आपः प्राणानिति प्राणान् एव यथा स्थानमिति यथा स्थानम् उपेति ह्वयते अग्निध इत्यग्नि इधे एति दधाति अग्निमुखानित्यग्निमुखान् एव ऋतून् प्रीणाति समिधमिति सम् इधम् एति दधाति उत्तरासामित्युत तरासाम् आहुतीनामित्याहुतीनाम् प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो इति समिद्वतीति समितवति एव जुहोति परिधीनिति परिधीन समिति मार्ष्टि पुनाति एव एनान् सकृत् सकृदिति सकृत् सकृत् समिति मार्ष्टि पराङ् इवाहि एतरिहि यज्ञः चतुः समिति पद्यते चतुष्पाद इति चतुः पादः पशवः पशून् एव अवेति रुन्धे ब्रह्मन् प्रेति स्थास्यामः इति आह अत्र वै एतरिहि यज्ञः श्रितः यत्र ब्रह्मा यत्र एव यज्ञः श्रितः ततः एव एनम् एति रभते यत् हस्तेन प्रमीवेदिति प्रमीवेत वेपनः स्यात् यत् शीर्ष्णा शीर्षक्तिमानिति शीर्षक्तिमान् स्यात् यत् तूष्णीम् आसीता असम्पृत्त इत्यसम्पृत्तः यज्ञः स्यात् प्रेति तिष्ठा इति एव ब्रूयात् वाचि वै यज्ञः श्रितः यत्र एव यज्ञः श्रितः ततः एव एनम् सम्प्रेति यच्छति देवा सवितः एतत् ते प्रेति आह इति आह प्रसूत्य इति प्रसूत्यै बृहस्पतिः ब्रह्मा इति आह सः हि ब्रह्मिष्ठः सः यज्ञं पाहि सः यज्ञपतिमिति यज्ञापतिं पाहि सः मां पाहि इति आह यज्ञाय यजमानाय आत्मने एतेभ्यः एव आशिषमित्य आशिषम् एति शास्ते अनार्त्यै आश्राव्येत्य आश्राव्य आह देवान् यजा इति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति इष्टाः देवताः अथ कथमे एते देवाः इति छन्दागुंसि इति ब्रूयात् गायत्रीं तृष्टुभम् जगतीम् इति अथो इति खलु आहुः ब्राह्मणाः वै छन्दागुंसि इति तान् एव तत् यजति देवाः वै यज्ञात् रुद्रम् अन्तः आयन् सः यज्ञम् अविध्यत् तं देवाः अभिसमिति अगच्छन्त कल्पता नः इदम् इति ते अब्रुवन् स्विष्टमिति सो इष्टं वै नः इदं भविष्यति यत् इमं राधयिष्यामः इति तत् स्विष्टकृत इति स्विष्टकृतः स्विष्टकृत्वमिति स्विष्टकृतत्वं तस्य आविद्धमित्याविद्धं नृते जगतीम् इति अथो इति खलु आहुः ब्राह्मणाः वै छन्दागुंसि इति तान् एव तत् यजति देवाः वै यज्ञात् रुद्रम् अन्तः आयन् सः यज्ञम् अविध्यत् तं देवाः अभिसमिति अगच्छन्त कल्पता नः इदम् इति ते अब्रुवन् स्विष्टमिति सो इष्टं वै नः इदं भविष्यति यत् इमं राधयिष्यामः इति तत् स्विष्टकृत इति स्विष्टकृतः स्विष्टकृत्वमिति स्विष्टकृतत्वं तस्य आविद्धमित्याविद्धं नृति अकृन्तन् यवेना सम्मितमिति सम्मितं तस्मात् यवमात्रमिति यवमात्रम् अवेति ध्येति अवेति ध्येत् यत् ज्यायः अवद्येदित्यवद्येत् रोपयेत् तत् यज्ञस्य यत् उपेति च स्तृणीयात् अभीति च घारयेत्
उभयतः सग्विश्वायेत्युभयतः सग्विश्वाये कुर्यात् अवदायेत्यवादाय अभीति घारयति द्विः समिति पद्यते द्विपादिति द्विपात् यजमानः प्रतिष्ठित्या इति प्रतिष्ठित्यै जगतीम् इति अथो इति खलु आहुः ब्राह्मणाः वै छन्दागुंसि इति तान् एव तत् यजति देवानां वै इष्टाः देवताः आसन् अथ अग्निः न उदिति अज्वलत् तं देवाः आहुतिभिरित्याहुतिभिः अनुयाजेष्वित्यनुयाजेषु अन्विति अविन्दन् यत् अनुयाजानित्यनुयाजान् यजति अग्निम् एव तत् समिति इन्धे एतदुः वै नाम आसुरः आसीत् सः एतर्हि यज्ञस्य आशिषमित्य आशिषम् अवृङ्क्त यत् ब्रूयात् एतत् या वा पृथिवी इति द्या वा पृथिवी भद्रम् अभूत् इति एतदुम् एव आसुरम् यज्ञस्य आशिषमित्य आशिषम् गमयेत् इदं या वा पृथिवी इति द्या वा पृथिवी भद्रम् अभूत् इति एव ब्रूयात् यजमानम् एव यज्ञस्य आशिषमित्य आशिषम् गमयति आत्मा सूक्तवाकमिति सूक्तवाकम् उत नमो वाकमिति नमः वाकम् इति आह इदम् अरात्मा इति वाव एतत् आह उपश्रित इत्युपश्रितः दिवः पृथिव्योः इति आह द्या वा पृथिव्योरिति द्या वा पृथिव्योः हि यज्ञः उपश्रित इत्युपश्रितः ओमन्वति इत्योमन्वति इते अस्मिन् यज्ञे यजमान द्या वा पृथिवी इति द्या वा पृथिवी ताम् इति आह आशिषमित्य आशिषम् एव एताम् एति शास्ते यत् ब्रूयात् सुपावसानेति सु उपावसाना च सध्यवसानेति सु अध्यवसाना च इति प्रमायुक इति प्रामायुकः यजमानः स्यात् यदा हि प्रमीयत इति प्रमीयते अथ इमाम् उपावस्यतीत्युपा अवस्यति सोपचरणेति सो सोपचरणेति सो उपचरणा च स्वधिचरणेति सो अधिचरणा च इति एव ब्रूयात् वरीयसी एव अस्मै गव्यूतिम् एति शास्ते एन प्रमायुक इति प्रमायुकः भवति तयोः आविदीत्य आविदे अग्निः इदं हविः अजुषता इति आह याः अया अक्ष्मा देवता आहताः अरीरधामा इति वाव एतत् आह यत् न निर्दिशेदिति निदिशेत् प्रतिवेशमिति प्रतिवेशम् यज्ञस्य आशीरित्य आशीः गच्छेत् एति शास्ते अयं यजमानः असौ इति आह निर्दिश्येति निदिश्य एव एनं स्वर्गमिति सुवहागं लोकं गमयति आयुः एति शास्ते सुप्रजास्त्वमिति सुप्रजाः त्वम् एति शास्ते इति आह आशिषमित्य आशिषम् एव एताम् एति शास्ते सजातवनस्यामिति सजातवनस्याम् एति शास्ते इति आह प्राणा इति प्राणाः वै सजाता इति सजाताः प्राणानिति प्राणान् एव न अन्तः एति तत् अग्निः देवः देवेभ्यः वनते वयम् अग्नेः मानुषाः इति आह अग्निः देवेभ्यः वनुते वयं मनुष्येभ्यः इति वाव एतत् आह इह गतिः वामस्य इदं च नमः देवेभ्यः इति आह याः च एव देवता आह यजति याः च न ताभ्यः एव उभयेभ्यः नमः करोति आत्मनः अनार्त्यै देवाः वै यज्ञस्य स्वगाकर्तारमिति स्वगाकर्तारं न अविन्दन् ते संयुमिति संयुं बार्हस्पत्यम् अब्रुवन् इमं नः यज्ञं स्वगेति स्वागा
कुरु इति सः अब्रवीत् यजान वः आद्य भागा विद्यात् स्वगेति स्वागा कुरु इति सः अब्रवीत् वरं वृणैयत् एव अब्राह्मणोक्त इत्यब्राह्मणा उक्तः अश्रद्दधान इत्यश्रत् दधानः यजातै सा मे यज्ञस्य आशीरित्या आशीः असत् इति तस्मात् यत् अब्राह्मणोक्त इत्यब्राह्मणा उक्तः अश्रद्दधान इत्यश्रत् दधानः यजते संयुमिति संयुम् एव तस्य बार्हस्पत्यं यज्ञस्य आशीरित्या आशीः गच्छति एतन्मम इति अब्रवीत् किं मे प्रजाया इति प्राजाया आह इति यः अपगुराता इत्यपगुरात ईशतेन यातयात् यः निहनदिति निहनत् सहस्रेण यातयात् यः लोहितं करवत् यावतः प्रस्कद्येति प्रस्कद्य पागुंसून् संगृह्णादिति संगृह्णात् तावतः संवत्सरानिति संवत्सरान् पितृलोकमिति पितृलोकं न प्रेति जानात् इति तस्मात् ब्राह्मणाय न अपेति गुरेत न नीति हन्यात् न लोहितं कुर्यात् एतावतः एन सा भवति तत् संयोरिति संयोः एति वृणीमहे इति आह यज्ञम् एव तत् स्वगेति स्वागा करोति तत् संयोरिति संयोः एति वृणीमहे इति आह संयुमिति संयुम् एव बार्हस्पत्यं भागधेयेनेति भागाधेयेन समिति अर्धयति गातुं यज्ञाय गातुं यज्ञपतय इति यज्ञापतये इति आह आशिषमित्या आशिषम् एव एता एति शास्ते सोमं यजति रेतः एव तत् दधाति त्वष्टारं यजति रेतः एव हितं त्वष्टा रूपाणि वीति करोति देवानां पत्नीः यजति मिथुनत्वायेति मिथुनात्वाय अग्निं गृहपतिमिति गृहपतिं यजते प्रतिष्ठित्या इति प्रतिष्ठित्यै जामि वै एतत् यज्ञस्य क्रियते यत् आज्येन प्रयाजा इति प्रयाजाः इज्यन्ते आज्येन पत्नी संयाजा इति पत्नी संयाजाः ऋचम् अनुच्येत्यनुच्य पत्नी संयाजानामिति पत्नी संयाजानां ऋचा यजति अजामि त्वायेत्यजामि त्वाय अथो इति मिथुनत्वायेति मिथुनात्वाय पंक्तिप्रायन इति पंक्तिप्रायनः वै यज्ञः पंक्त्युदयन इति पंक्ति उदयनः पंच प्रयाजा इति प्रयाजाः इज्यन्ते चत्वारः पत्नी संयाजा इति पत्नी संयाजाः समिष्टयजुरिति समिष्टयजुः पंचमं पंक्तिम् एव अन्विते प्रयन्तीति प्रयन्ति पंक्तिम् अनु उदितीयन्ति युक्ष्वा हि देवहूतमानिति देवहूतमान् अश्वान् अग्ने रथीः इवानीति होता पूर्व्यः सदः उतानः देवान् अच्छा वोचः विदुष्टर इति विदुहूतरः श्कत विश्व आभार्य अकृधि त्वं हायत यविष्ठ्य सहसः सूनो आहुतेत्य आहुतार्तावेत्यर्ता यज्ञियः भुवः अयम् अग्निः सहस्रिणः वाजस्य शतिनः पतिः मूर्धा कविः रयीणां तं नेमिं ऋभवः यथा एति नमस्व सहूतिभिरिति सहूतिभिः नेदीयः यज्ञम् अंगिरः तस्मै नूनम् अभिद्यव इत्यभिद्यवे वाचा विरूपेति विरूपा नित्यया कृष्णे चोदस्व सुष्टुतिमिति सुस्तुतिं कम् उ स्वित् अस्या सेनया अग्नेः अपाकचक्षस इत्यपाक चक्षसः पणिं गोषु स्तरामहे मा नः देवानाम् इषः प्रस्नातिरिति प्रस्नातिः इव उस्राः कृशं नः सुः अग्नियाः मा नः समस्या दूढ्यः परिद्वेषस इति परिद्वेषसः अगंहतिः ऊर्मिः नावम् एति वधीत नमः ते अग्ने ओजसे गृह्णन्ति देवाकृष्टयः अमैः अमित्रम् अर्दया कुवित् स्विति नः गविष्टय इति गो इष्टये अग्ने
संवेशिष इति संवेशिषः रयिम् उरु कृदित्युरु कृत उरु नः कृधिमा नः अस्मिन् महाधन इति महाधने परेति वर्ग भारभर्दिति भारभृत् यथा संवर्गमिति संवर्गं समिति रयिं यया अन्यम् अस्मत् भियै इयम् अग्ने सिषक्तो दुच्छुना वर्धानः अमवदित्यमावत् शवः यस्य अजुषत् नमस्विनः शमीम् अदुर्मखस्येत्यदुः मखस्य वा आतं घायित अग्निः वृथा अवति परस्याः अधीति संवत इति संवतः अवरान् अभीएति तदा यत्र अहम् अस्मि तान् अवात् विद्महि ते पुरा वयम् अग्ने पितुः यथा अवसः अधा ते सुम्नम् ईमहे यः उग्रः इव शर्यहेति शर्याः तिग्मशृङ्ग इति तिग्मशृङ्गः नापगंसकः अग्ने पुरः रुरोजिथा सखायः समिति वः सम्यञ्चम् इशम् स्तोमं च अग्नये परिशिष्टाय क्षितीनाम् ऊर्जः नप्त्रे सहस्वते सगं समिति सं इत युवसे वृषन् अग्ने विश्वानि अर्यः इडः पदे समिति इध्यसे सह नः वसूनि एति भरा प्रजापत इति प्रजापते सह वेद सोमापूषणेति सोमापूषण इमौ देवौ उशन्तः त्वा आहवामहे उशन्तः समिति इधीमहि उशन् उशतः एति वः पितॄन् हविषे अत्तवे त्वं सोमा प्रचिकित इति प्राचिकितः मनीषा त्वं रजिष्ठम् अन्विति नेषी पन्था तव प्रणीतीति प्रणीति पितरः नः इन्दो इति देवेषु रत्नम् अभजन्ता धीरा आह त्वया आहि नः पितरः सोम पूर्वे कर्माणि चक्रुः पवमान धीरा आह वन्वन् अवातः परिधीनिति परिधीन् अपेति ऊर्नो वीरेभिः अश्वैः मघवेति मघवा भवा नः त्वं सोमा पितृभिरिति पितृभिः संविधान इति संविधानः अन्विति द्यावा पृथिवी इति द्यावा पृथिवी एति ततन्था तस्मै ते इन्दो इति हविषा विधेमा वयं स्यामापतयः रयीणा अग्निश्वात्ता इत्यग्नि स्वात्ताः पितरः एति इह गच्छता सदः सद इति सदः सदः सदता सुप्रणीतय इति सुप्रणीतयः अत्ता हवीगुंषि प्रयतानीति प्रायतानि बर्हिषि अथ रयिं सर्पवीरमिति सर्पवीरं दधातना बर्हिषद इति बर्हि सदः पितरः ऊती अर्वाक् इमा वः हव्या चक्रमा जुषध्वं ते एति गता अवसा शन्तमेनेति शन्तमेन अथ अस्मभ्यमित्यस्माभ्यं शं योः अरपः दधाता एति अहं पितॄन् सुविदत्रानिति सुविदत्रान् अवित्सि नपातं च विक्रमणमिति विक्रमणं च विष्णोः बर्हिषद इति बर्हिषदः ये स्वधयेति स्वाधया सुतस्य भजन्ता पित्वः ते इह आगमिष्ठा इत्यागमिष्ठाः उपहूता इत्युपाहूताः पितरः सौम्यासः बर्हिष्येषु निधिष्विति निधिषु प्रियेषु ते एति गमन्तु ते इह श्रुवन्तु अधीति ब्रुवन्तु ते अवन्तु अस्मान् उदीरताम् अवरे उदिति परासः उदिति मध्यमाः पितरः सौम्यासः असुं ये ईयुः अवृकाः ते नः अवन्तु पितरः अवेषु इदं पितृभ्य इति पितृभ्यः नमः अस्तु अद्याये पूर्वासः ये उपरासः ईयुः ये पार्थिवे रजसि एति निषत्ता इति निसत्ताः ये वा नूनं सुव्रजना स्विति सुव्रजनासु भिक्षु अध यथा नः पितरः परासः प्रत्नासः अग्ने ऋतम् आशुषाणा इत्याशुषाण ऋतम् आशुषाणाः शुचि इत अयन् दीधितिम् उक्थशास इत्युक्थशासः क्षामा भिन्दन्तः अरुणीः अपेति ब्रन् यत् अग्ने कव्यवाहना पितृ कव्यवाहनेति कव्यवाहना पितॄन् यक्षी ऋता वृध इत्यर्था वृधः प्रेति च हव्यानि वक्ष्यसि
देवेभ्यः च पितृभ्य इति पितृभ्यः त्वम् अग्ने ईडितः जातवेद इति जातवेदः अवाट हव्यानि सुरभीनि कृत्वा प्रेति अदाः पितृभ्य इति पितृभ्यः स्वधयेति स्वाधया ते अक्षन् अद्धि त्वं देवा प्रयतेति प्रायता आहवीगुंषि मातली कव्यैः यमः अंगिरोभिरित्यंगिरःभिः बृहस्पतिः ऋक्वभिरितृक्वाभिः वावृधानः यान् च देवाः वावृधुः ये च देवान् स्वाहा अन्ये स्वधयेति स्वाधया अन्ये वदन्ति इमं यमा प्रस्तरमिति प्रस्तरम् एतिः सीदा अंगिरोभिरित्यंगिरःभिः पितृभिरिति पितृभिः संविधान इति संविधानः एति त्वा आमन्त्राः कविशस्ता इति कविशस्ताः वहन्तु एना राजन् हविषा आमादयस्व अंगिरोभिरित्यंगिरःभिः एति गहि यज्ञियेभिः यमा वैरूपैः इह आदयस्व विवस्वन्तं हुवे यः पिता ते अस्मिन् यज्ञे बर्हिषि एति निषद्येति निसद्य अंगिरसः नः पितरः नवग्वाः अथर्वाणः भृगवः सौम्यासः तेषां वयं सुमताविति सोमतौ यज्ञियानाम् अपीति भद्रे सौमनसे स्यामा ओम प्रजापतिरिति प्रजापतिः अकामयता प्रजा इति प्रजाः सृजया इति सः तपः अतप्यता सः सत्पान् असृजता सः अकामयता प्रजा इति प्रजाः सृजया इति सः द्वितीयम् अतप्यता सः वयागुंसि असृजता सः अकामयता प्रजा इति प्रजाः सृजया इति सः तृतीयम् अतप्यता सः एतम् दीक्षितवादमिति दीक्षितवादम् अपश्यत् तम् अवदत् ततः वै सः प्रजापतिरिति प्रजापतिः असृजता यः तपः तप्त्वा दीक्षितवादमिति दीक्षितवादम् वदति प्रजा इति प्रजाः एव तत् यजमानः सृजते यत् वै दीक्षितः अमेध्यं पश्यति अपेति अस्मात् दीक्षा क्रामति नीलम् अस्याहरः वीति एति अबद्धं मनः दरिद्रं चक्षुः सूर्यः ज्योतिषां श्रेष्ठः दीक्षे मा आहासीः इति आहा न अस्मात् दीक्षा अपेति क्रामति न अस्या नीलं नाहरः वीति एति यत् वै दीक्षितम् अभिवर्षतीत्यभिवर्षति दिव्याः आपः अशान्ताः ओजः बलं दीक्षाम् तपः अस्या निर्तिघ्नन्ति उन्दतीः बलं धत्ता ओजः धत्ता बलं धत्ता मा मे दीक्षां मा तपः निर्तिमधिष्ठा इति आह एतत् एव सर्वम् आत्मन् धत्ते न अस्या ओजः बलं न दीक्षां न तपः निर्तिघ्नन्ति अग्निः वै दीक्षितस्य देवता सः अस्मात् एतरिः तिरः इव यरिः याति तम् ईश्वरं रक्षागुंसि हन्तो ओहो भद्रात् अभीति श्रेयः प्रेतिः बृहस्पतिः पुर एतेति पुरः एताते अस्तु इति आह ब्रह्म वै देवानां बृहस्पतिः तम् एव अन्वारभत इत्यनो आरभते सः एनं समिति पारयति एति इदम् अगन्मा देवयजनमिति देवायजनं पृथिव्याः इति आह देवयजनमिति देवायजनं हि एषः पृथिव्याः आगच्छतीत्या आगच्छति यः यजते विश्वे देवाः यत् अजुषन्त पूर्वे इति आह विश्वे हि एतत् देवाः जोषयन्ते यत् ब्राह्मणाः ऋक्सामाभ्यामित्यर्क्सामाभ्यां यजुषा संतरन्त इति संतरन्तः इति आह ऋक्सामाभ्यामित्यर्क्सामाभ्यां हि एषः यजुषा संतरतीति संतरति यः यजते राजः पोषेण समिति इषा मदेमा इति आह आशिषमित्य आशिषम् एव एताम् एति शास्ते एषः ते गायत्रः भागः इति मे सोमाय ब्रूतात् एषः ते त्रैष्टुभः जागतः भागः इति मे सोमाय ब्रूतात् छन्दो मानामिति छन्दः मानां साम्राज्यमिति साम्राज्यम्
गच्छ इति मे सोमाय ब्रूतात् यः वै सोमं राजानं साम्राज्यमिति साम्राज्यं लोकं गमयित्वा क्रीणाति गच्छति स्वानाम् साम्राज्यमिति साम्राज्यं छन्दागुंसे खलु वै सोमस्य राज्ञः साम्राज्य इति साम्राज्यः लोकः पुरस्तात् सोमस्य क्रयात् एवम् अभीति मन्त्रयेत साम्राज्यमिति साम्राज्यम् एव एनं लोकं गमयित्वा क्रीणाति गच्छति स्वानाम् साम्राज्यमिति साम्राज्यं यः वै तानो नप्त्रस्येति तानो नप्त्रस्य प्रतिष्ठामिति प्रतिष्ठां वेद प्रतीति एव तिष्ठति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न प्राश्यन्तीति प्राश्यन्ति न युक्वते अथ क्व तानो नप्त्रमिति तानो नप्त्रं प्रतीति तिष्ठति इति प्रजापताविति प्रजापतौ मनसि इति ब्रूयात् त्रिः अवेति जिघ्रेत् प्रजापताविति प्रजापतौ त्वा मनसि जुहोमि इति एषा वै तानो नप्त्रस्येति तानो नप्त्रस्य प्रतिष्ठेति प्रतिष्ठायः एवं वेद प्रतीति एव तिष्ठति यः वै अध्वर्योः प्रतिष्ठामिति प्रतिष्ठा वेद प्रतीति एव तिष्ठति यतः मन्येत अनभिक्रम्येत्यनभिक्रम्याहोष्यामि इति तत् तिष्ठन् एति श्रावयेत् एषा वै अध्वर्योः प्रतिष्ठेति प्रतिष्ठा यः एवं वेद प्रतीति एव तिष्ठति यत् अभिक्रम्येत्यभिक्रम्य जुहुयात् प्रतिष्ठाया इति प्रतिष्ठाय आहायात् तस्मात् समानत्रातिष्ठता होतव्यं प्रतिष्ठित्या इति प्रतिष्ठित्यै यः वै अध्वर्योः स्वं वेद स्ववानिति स्ववान् एव भवति सृक् वै अस्यास्वं वायव्यम् अस्यास्वं चमसः अस्यास्वं यत् वायव्यं वा चमसं वा अनन्वारभ्येत्यननो आरभ्यात् आश्रावजेदित्या आश्रावजेत् स्वात् इयात् तस्मात् अन्वारभ्येत्यनो आरभ्य आश्राव्यमित्या आश्राव्यं स्वात् एव न एति यः वै सोमम् अप्रतिष्ठाप्येत्यप्रतिष्ठाप्य स्तोत्रम् उपाकरोतीत्युपाकरोति अप्रतिष्ठित इत्यप्रतिष्ठितः सोमः भवति अप्रतिष्ठित इत्यप्रतिष्ठितः स्तोमः अप्रतिष्ठितानीत्यप्रतिष्ठितानि उक्तानि अप्रतिष्ठित इत्यप्रतिष्ठितः यजमानः अप्रतिष्ठित इत्यप्रतिष्ठितः अध्वर्युः वायव्यं वै सोमस्य प्रतिष्ठेति प्रतिष्ठा चमसः अस्य प्रतिष्ठेति प्रतिष्ठा सोमः स्तोमस्य स्तोमः उत्थानां ग्रहं वा गृहीत्वा चमसं वा उन्नीयेत्युत्नीय स्तोत्रम् उपाकुर्यादित्युपाकुर्यात् प्रतीति एव सोमं स्थापयति प्रतीति स्तोमं प्रतीति उक्तानि प्रतीति यजमानः तिष्ठति प्रतीति अध्वर्युः यज्ञं वै एतत् समिति भरन्ति यत् सोमक्रयण्य इति सोमक्रयण्यै पदं यज्ञमुखमिति यज्ञामुखं हविर्धाने इति हविः धाने यरिः हविर्धाने इति हविः धाने प्राची इति प्रवर्तये युरिति प्रवर्तयेयुः तर्हि तेन अक्षम् उपेति अंज्यात् यज्ञमुख इति यज्ञमुखे एव यज्ञम् अनुसमिति तनोति प्राञ्छम् अग्निं प्रेति हरन्ति उदिति पत्नीम् एति नयन्ति अन्विति अनागंसि प्रेति वर्तयन्ति अथा वै अस्य एषः धिष्ठियः हीयते एषः अन्विति ध्यायति सः ईश्वरः रुद्रः भूत्वा प्रजामिति प्राजा पशून् यजमानस्य शमयितोः यरिहि पशुम् आप्रीतमित्याप्रीतम् उदंशम् नयन्ति तर्हि तस्य पशुश्रपणमिति पशुश्रपणं हरेत् तेन एव एनं भागिनं करोति यजमानः वै आहवनीय इत्या आहवनीयः यजमानं वै एतत् वीतीकर्षन्ते त्वाय यदि पशोः अवदानमित्यवदानं नश्येत आज्यस्य प्रत्याख्यायमिति प्रति आख्यायम् अवेति चेत् सा एव ततः प्रायश्चित्तिः ये पशुं मथ्नीरन्निति विमथ्नीरन् यः तान् कामयेत आर्तिम् एतिर्च्छेयुः इति कुवित अङ्गा इति नमो वृत्तिवत्येति नमो वृत्तिवत्या आर्च आग्नि इध्र इत्याग्नि इध्र एजुहुयात् नमो वृत्तिमिति नमः वृत्तिम् एव एषा वृङ्क्ते एताजक आर्तिम् एति ऋच्छन्ति
प्रजापतेरिति प्रजापतेः जायमानाः प्रजा इति प्राजाः जाताः छायाः इमाः तस्मै प्रति प्रेति वेदया चिकित्वान् अन्विति मन्यताम् इमं पशुं पशुपत इति पशुपते एते अद्या बध्नामि अग्ने संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः అఖిల సామ్రాజ్యము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము పాల జలధి కమలాల పానుపు కాంతకు నీ ఉరము ప్రమదపు నీ మనసు పాల జలధి प्रजापतेरिति प्रजापतेः जायमानाः प्रजा इति प्राजाः जाताः छायाः इमाः तस्मै प्रति प्रेति वेदया
चिकित्वान् अन्विति मन्यताम् इमं पशुं पशुपत इति पशुपते एते अद्य बध्नामि अग्ने सुकृतस्येति सुकृतस्य मध्ये अन्विति मन्यस्व सुयजेति सुयजा यजामाजुष्टं देवानाम् इदम् अस्तु हव्यम् प्रजानन्त इति प्रजानन्तः प्रतीति गृह्णन्ति पूर्वे प्राणमिति प्राणम् अंगेभ्यः परीति आचरन्तमित्या आचरन्तम् सुवर्गमिति सुवहागं याहि पथिभिरिति पथिभिः देवयानैरिति देवायानैः ओषधीषु प्रतीति तिष्ठा शरीरैः येषाम् ईशे पशुपतिरिति पशुपतिः पशूनां चतुष्पदामिति चतुःपदाम् उत च द्विपदामिति द्विपदाम् निष्क्रीत इति निःक्रीतः अयं यज्ञियं भागम् एतो राजः पोषाः यजमानस्य सन्तो ये बध्यमानम् अन्विति बध्यमानाः अभ्यैक्षन्तेत्यभिऐक्षन्त ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని గక్కనను మంగళాష్టకములు చదువరో తక్కక జేగట వేసి తప్పకుండాను
చదువరో తక్కక జేగట వేసి తప్పకుండాను నిక్కి నిక్కి చూచేరదే నెరితెర తీయరో నిక్కి నిక్కి చూచేరదే నెరితెర తీయరో ఒక్కటైరి కొంగు ముళ్ళు ఒనరగవేయరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।